ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसाधनं। श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ ध्रुवन्ते राजा वरुणो ध्रुवन्धेनो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं। देवीं वाचमजनयन्त देवोस्त्वां विश्वरूपाः पशवो वदन्ति। सा नो मन्द्रेशमूर्जं दुहानाधेनुर्वागस्मा नुपसुष्ठुतैतु। ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाम्बां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वाधसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। ॐ तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येशानः यदह्नेनातिरोहति। एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः। दीपं दर्शयामि साज्यत्रिवर्तसंयुक्तं वह्निना योजितं प्रियं ग्रहाणमङ्गलं दीपं त्रैलोक्यं तिमिरापः। धूपमाघ्रापयामि वनस्पत्युर्भवे दिव्यै नानागन्धैः सुसंयुतम्। आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। दीपं दर्शयामि धूपमाघ्रापयामि। नारिकेलफलं समर्पयामि। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वर्तेन परिषिञ्चामि। अमृतमस्तु अमृतोपस्तरणमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। नैवेद्यानन्तर ताम्बूलं समर्पयामि। ताम्बूलचर्वणानन्तरमङ्गलं नीराजनं समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। हर नमः पार्वतीपतये हर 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 महादेव। मङ्गलनीराजनानन्तरं सुवर्णमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिण नमस्कारं समर्पयामि। ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्षन्ति प्रदक्षिणं पदे पदे। ॐ श्री गोविन्दाय नमः। गोविन्दाय नमः। गोविन्दाय नमः। ॐ श्री राजाधिराजाय विद्महे एकदन्ताय धीमहि तन्नो गणपतिः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो महालक्ष्मी प्रचोदयात्। सकल श्रीकृष्णाय नमस्काराणि समर्पयामि। पुष्पमालाङ्कृत समर्पयामि। ॐ हरिः ॐ।